श्रीपरमात्मने नमः। श्रीगोपालसहस्रनामस्तोत्रम्। पार्वत्युवाच कैलासशिखरे रम्ये गौरी पृच्छति शङ्करम् ब्रह्माण्डखिलनाथस्त्वं सृष्टिसंहारकारकः त्वमेव पूज्यसे लोकै ब्रह्मविष्णुसुरादिभिः नित्यं पठसि देवेश कस्य स्तोत्रं महेश्वर आश्चर्यमिदमत्यन्तं जायते मम शङ्कर तत्प्राणेश महाप्राज्ञ संशयं छिन्दि शङ्कर। श्रीमहादेव उवाच धन्यासि कृतपुण्यासि पार्वती प्राणवल्लभे रहस्यातिरहस्यं च यत्पृच्छसि वरानने स्त्रीस्वभावान् महादेवी पुनस्त्वं परिपृच्छसि गोपनीयं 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 प्रयत्नतः दत्ते च सिद्धिहानिः स्यात् तस्माद्यत्नेन गोपयेत् इदं रहस्यं परमं पुरुषार्थप्रदायकम्। धनरत्नौघमाणिक्य तुरङ्गमगजादिकं ददाति स्मरणादेव महामोक्षप्रदायकम् तत्तेऽहं सम्प्रवक्ष्यामि शृणुष्वावहिता प्रिये योऽसौ निरञ्जनो देवश्चित्स्वरूपी जनार्दनः संसारसागरोत्तार कारणाय सदा नृणां श्रीरङ्गादिकरूपेण त्रैलोक्यं व्याप्य तिष्ठति ततो लोका महामूढा विष्णुभक्तिविवर्जिताः निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः निरञ्जनो निराकारो भक्तानां प्रीतिकामदः वृन्दावनविहाराय गोपालं रूपमुद्वहन् मुरलीवादनाधारी राधायै प्रीतिमावहन् अंशांशेभ्यः समुन्मील्य पूर्णरूपकलायुतः श्रीकृष्णचन्द्रो भगवान् नन्दगोपावरोद्यतः धरणीरूपिणी माता यशोदानन्ददायिनी द्वाभ्यां प्रयाचितो नाथो देवक्यां वसुदेवतः ब्रह्मणाभ्यर्थितो देवो देवैरपि सुरेश्वरी जातो वन्यां मुकुन्दोऽपि मुरलीवेदरेचिका तया सार्धं वचः कृत्वा ततो जातो महीतले संसारसारसर्वस्वं श्यामलं महदुज्ज्वलम् एतज्ज्योतिरहं वेद्यं चिन्तयामि सनातनम् गौरतेजो विनायस्तु श्यामतेजः समर्चयेत् जपेद्वाध्यायते वापि स भवेत् पातकी शिवे स ब्रह्मः सुरापि च स्वर्णस्तेयी च पञ्चमः एतैर्दोषैर्विलिप्येत तेजो भेदान्महेश्वरी तस्माज्ज्योतिरभूद्वेधा राधा माधवरूपकम् तस्मादिदं महादेवी गोपालेनैव भाषितम् दुर्वाससो मुनेर्मोहे कार्तिक्यां रासमण्डले ततः पृष्टवती राधा सन्देहं भेदमात्मनः निरञ्जनात् समुत्पन्नं मयाधीतं जगन्मयी श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च ततो नारदतः सर्वं विरला वैष्णवास्तथा कलो जानन्ति देवेशि गोपनीयं प्रयत्नतः
शठाय कृपणायाथ दाम्भिकाय सुरेश्वरी ब्रह्महत्यामवाप्नोति तस्माद्यत्नेन गोपयेत् इति विनियोगः। अस्य श्रीगोपालसहस्रनामस्तोत्रमन्त्रस्य श्रीनारदऋषिः अनुष्टुप् छन्दः। श्रीगोपालो देवता कामो बीजं मायाशक्तिः चन्द्रः कीलकं श्रीकृष्णचन्द्रभक्तिरूपफलप्राप्तये श्रीगोपालसहस्रनामजपे विनियोगः। अथवा ॐ ऐं क्लीं बीजं श्रीं ह्रीं शक्तिः श्रीवृन्दावननिवासः कीलकं श्रीराधाप्रियं परमं ब्रह्मेति मन्त्रः धर्मादिचतुर्विध पुरुषार्थसिद्ध्यर्थे जपे विनियोगः। करन्यासः ॐ क्लां अंगुष्ठाभ्यां नमः। ॐ क्लीं तर्जनीभ्यां नमः। ॐ क्लूं मध्यमाभ्यां नमः। ॐ क्लैं अनामिकाभ्यां नमः। ॐ क्लौं कनिष्ठिकाभ्यां नमः। ॐ क्लः करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः ॐ क्लां हृदयाय नमः। ॐ क्लीं शिरसे स्वाहा। ॐ क्लूं शिखायै वषट्। ॐ क्लैं कवचाय हुं। ॐ क्लौं नेत्रत्राय वौषट्। ॐ क्लः अस्त्राय फट्। ध्यानं कस्तूरीतिलकं ललाटपटले वक्षः स्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्ते परिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दिवरकान्तिमिन्दुवदनं ब्रह्मावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोपसङ्घावृतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषं भजे। श्रीगोपालसहस्रनामस्तोत्रम्। ॐ क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदाङ्गपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुः भर्ता हर्ता वाराहमूर्तिमान् नारायणो हृषीकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः शर्वरीप्रियकारकः कमलामुखलोलाक्षः पुण्डरीकशुभावहः दुर्वासाः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः
नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हली दुर्दममर्दनः सहस्राक्षपुरीभेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बलारातिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधिः श्रीपतिः श्रीनिधिः श्रीमान् मामतिः प्रतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः रेवती रमणो रामश्चञ्चलश्चारुलोचनः रामायणशरीरोऽयं रामी रामः श्रियः पतिः सर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधयितो राधी राधाचित्तप्रमोदकः राधारतिसुखोपेतो राधामोहनतत्परः राधावशीकरो राधा हृदयाम्भोजषट्पदः राधालिङ्गनसम्मोहो राधानर्तनकौतुकः राधासञ्जातसम्प्रीति राधाकामफलप्रदः वृन्दापतिः कोशनिधिः कोकशोकविनाशकः चन्द्रापतिश्चन्द्रपतिश्चण्डकोदण्डभञ्जनः रामो दशरथी रामो भृगुवंशसमुद्भवः आत्मा रामो जितक्रोधो मोहो मोहन्दभञ्जनः वृषभानुर्भवो भावः काश्यपिः करुणानिधिः कोलाहलो हलिहाली हेलीहलधरप्रियः राधामुखाब्जमार्तण्डो भास्करो रविजो विदुः विधिर्विधाता वरुणो वारुणो वारुणिप्रियः रोहिणी हृदयानन्दे वसुदेवात्मजो बली नीलाम्बरो रोहिणेयो जरासन्धवधूमलः नागो नवाम्भो विरुदो वीरः वरदो बली गोपथो विजयी विद्वान् शिपिविष्टः सनातनः परशुरामवचोग्राही वरग्राही श्रीगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नीयशस्त्राता जराव्याधिविघातकः द्वारकावासतत्त्वज्ञो हुताशनवरप्रदः यमुनावेगसंहारी नीलाम्बरधरः प्रभुः विभुः शरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंशविनाशनः वामनो वामनीभूतो वमनो वमनारुहः यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उलूखली महामानी दामबद्धाः वैषमी भक्तानुकारी भगवान् केशवोचलधारकः केशिहा मधुहा मोही वृषासुरविघातकः अघासुरविनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान् कंसमृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कन्दर्पकोटिलावण्यश्चन्द्रकोटिसुशीतलः
रविकोटिप्रतीकाशो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारिः सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियोदान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषणसंहारी साकेतपुरवासनः चन्द्रावलीपतिः कूलः केशी कंसवधूमरः माधवो मधुहा माध्वी को माधवो मधुः मुञ्जाटवीगाहमानो धेनुकारिर्धरात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः तथा तालवनोद्देशे भाण्डीरवनशङ्खः तृणावर्तकथाकारी वृषभानुसुतापतिः राधा प्राणसमो राधा वदनाब्जमधुव्रतः गोपीरञ्जनदैवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्दोहो गोपिकाप्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गीरङ्गमहीरुहः कामः कामारिभक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्षः क्रोढीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभोधुरी भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूडावधूध्मामो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजो जयः फाल्गुनः फाल्गुनसखो विराधवधकारकः रुक्मिणी प्राणनाथञ्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसुरो भामो भामको भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीदामशोभाढ्यो जालन्धरविनाशनः शूरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः रविस्तमोहावह्निश्च वाडवो वडवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वरोधकः प्रपञ्ची पञ्चरूपश्च लता गुल्मश्च गोपतिः गङ्गा च यमुना रूपो गोदावेत्रवती तथा कावेरी नर्मदा तापी गण्डकी सरयुस्तथा राजसस्तामसः सत्त्वी सर्वाङ्गी सर्वलोचनः
सुधामयो मृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः शचीपतिः वंशी वंशधरो लोको विलोको मोहनाशनः रावो बालो बालबलाहकः शिवो रुद्रो नलो नीलो लाङ्गलीलाङ्गलाश्रयः पारदः पावनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो मायी महामायो महामखी वृषो वृषाकपिः कालः काली दमनकारकः कुब्जा भाग्यप्रदो वीरो रजकक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी राधारमणसुन्दरः द्वादशारण्यसम्भोगी शेषनागफणालयः कामः श्यामः सुखः श्रीदः श्रीपतिः श्रीनिधिः कृतिः हरिर्हरो नरो नारो नरोत्तम इषु प्रियः गोपाली चित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर्विधुर्धाता भ्राता क्रूरपरायणः रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनं वने वनाध्यक्षो महावन्द्यो महामुनिः स्यमन्तकमणि प्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धि वार्धिन्यः सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारकजनप्रियः गोपालरमणी भर्ता साम्बकुष्ठविनाशनः रुक्मिणीहरणः प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः स्वः श्रेयसं शिवं भद्रं भावुकं भविकं शुभं शुभात्मकः शुभः शास्ता प्रशास्ता मेघनादः ब्रह्मण्यदेवो दीनानामुद्धारकरणक्षमः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किली मिली हीली गिली गोली गोलो गोलालयो गुली गुग्गुली मारकी शाखी वटः पिप्पलकः कृति म्लेच्छः कालहर्ता च यशोदा यश एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांशुर्महाभानुर्वीरबाहुर्महोदधिः समुद्रोब्दीरकूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञापरिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कम्बलाश्वतरो रामो रामायणप्रवर्तकः द्योर्दिवो दिवसो दिव्यो भव्यो भाविभयापहः पार्वती भाग्यसहितो
भ्राता लक्ष्मीविलासवान् विलासी साहसी सर्वी गर्वी गर्वितलोचनः मुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमादिर्यमनो यामी यामविधायकः वंसुली पांसुः पाण्डुरर्जुनवल्लभः ललिता चन्द्रिका माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिः प्रभुः मणिर्दिनमणिश्चैव केदारो बदराश्रयः बदरीवनसम्प्रीतो व्यासः सत्यवती सुतः अमरारिनिहन्ता च सुधा सिन्धुर्विधूदयः चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीदः श्रीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो वेद्योदयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणोऽनन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः संकर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूतसंनिभः कलाक्षयश्च सर्वज्ञः कमलारूपतत्परः ऋषिकेशः पीतवासो वसुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीताशनः प्रभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररथः शार्ङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः बृन्दावनचरः शौरिर्वेणुवाद्यविशारदः तृणावर्तान्तको भीमो साहसो बहुविक्रमः शकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसङ्घातः पूतनान्रीन्रिकेसरी पितामहो गुरः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुः प्राज्ञो प्रतर्क्यः स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरुः क्षीराब्धिशयनो धाता लक्ष्मीवां लक्ष्मणाग्रजः धात्रीपतिरमेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः कोटिमन्मथसौन्दर्यो जगन्मोहनविग्रहः मन्दस्मिततमो गोपो गोपिका परिवेष्टितः फुल्लारविन्दनयनश्चाणूरान्ध्रनिषूदनः इन्दीवरदलश्यामो बहिर्बर्हावतंसकः मुरलीनिनदाह्लादो दिव्यमाल्याम्बराश्रयः
सुकपोलयुगः शुभ्रू युगलः सुललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीरञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथवैभवः गोपनारी प्रियोदान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिः श्रीधामा तारको मूलकारणं सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरहारी च मुरारिर्वैरिमर्दनः आदितेयप्रियो दैत्य भीकरश्चेन्दुशेखरः जरासन्धकुलध्वंसी कंसारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्यभामा जाम्बवती प्रियः मित्रविन्दानाग्नजिति लक्ष्मणा समुपासितः सुधाकरकुले जातो नन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रासूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीशो भौममोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वैद्यो ब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभावः कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहार कारणं सर्वकारणं गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वसेनः सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसंज्ञः सर्वधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः दमघोषसुतद्वेषी बाणबाहुविखण्डनः भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थस्यन्दनसारथिः नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशयनो वैनतेयरथोजयी अव्याहतबलैश्वर्य सम्पन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी
क्षेत्रज्ञो ज्ञानदायकः योगीर्हृत्पङ्कजावासो योगमायासमन्वितः नादमिन्दुकलातीतश्चतुर्वर्गफलप्रदः सुषुम्नामार्गसञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमनः प्राण साक्षी चेतः प्रसादकः सूक्ष्मः सर्वगतो देहि ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् समस्तभुवनाधारः समस्तप्राणरक्षकः समस्तसर्वभावज्ञो गोपिका प्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो गोपवेषधरो हरिः कलापकुसुमश्यामः कोमलः शान्तविग्रहः गोपाङ्गनावृतोऽनन्तो वृन्दावनसमाश्रयः वेणुवादरतः श्रेष्ठो देवानां हितकारकः बालक्रीडासमासक्तो नवनीतस्य तस्करः गोपालकामिनीजारश्चोरजारशिखामणिः परं ज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्र शेखरो देवशेखरः विज्ञानज्ञानसन्धानस्तेजो राशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रहः भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः भक्ताधीनमनाः पूज्यो भक्तलोकशिवङ्करः भक्ताभीष्टप्रदः सर्व भक्ताघौघनिकृन्तनः अपारकरुणासिन्धुर्भगवान् भक्ततत्परः इति श्रीसम्मोहनतन्त्रे पार्वतीश्वरसंवादे श्रीगोपालसहस्रनामस्तोत्रं सम्पूर्णम् माहात्म्यम् इति श्रीराधिकानाथ सहस्रं नाम कीर्तनं स्मरणात् पापराशीनां खण्डनं मृत्युनाशनं वैष्णवानां प्रियकरं महारोगनिवारणं ब्रह्महत्यासुरापानं परस्त्रीगमनं तथा परद्रव्यापहरणं परद्वेषसमन्वितं मानसं वाचिकं कायं यत्पापं पापसम्भवम् सहस्रनामपठनात् सर्वं नश्यति तत्क्षणात् महादारिद्र्ययुक्तो यो वैष्णवो विष्णुभक्तिमान् कार्तिक्यां सम्पठेद्रात्रौ शतमष्टोत्तरं क्रमात् पीताम्बरधरो धीमान् सुगन्धि पुष्पचन्दनैः पुस्तकं पूजयित्वा तु नैवेद्यादिभिरेव च राधाध्यानाङ्कितो धीरो वनमालाविभूषितः शतमष्टोत्तरं देवी पठेन्नाम सहस्रकम् तुलसीमालया युक्तो वैष्णवो भक्तितत्परः रविवारे च शुक्रे च द्वादश्यां श्राद्धवासरे ब्राह्मणं पूजयित्वा च भोजयित्वा विधानतः यः पठेद्वैष्णवो नित्यं स याति हरिमन्दिरं कृष्णेनोक्तं राधिकायै मयि प्रोक्तं पुरा शिवे नारदाय मया प्रोक्तं नारदेन प्रकाशितं
मया त्वयैवरारोहे प्रोक्तमेतत् सुदुर्लभम् गोपनीयं प्रयत्नेन न प्रकाश्यं कथञ्चन शठाय पापिने चैव लम्पटाय विशेषतः न दातव्यं न दातव्यं न दातव्यं कदाचन देयं शिष्याय शान्ताय विष्णुभक्तिरताय च गोदान ब्रह्मयज्ञादेर्वाजपेय शतस्य च अश्वमेधसहस्रस्य फलं पाठे भवेद् ध्रुवम् एकादश्यां नरः स्नात्वा सुगन्धिद्रव्यतैलकैः आहारं ब्राह्मणे दत्त्वा दक्षिणां स्वर्णभूषणम् तत आरम्भकर्तास्मात् सर्वं प्राप्नोति मानवः शतावृत्तं सहस्रं च यः पठेद्वैष्णवो जनः श्रीवृन्दावनचन्द्रस्य प्रसादात् सर्वमाप्नुयात् यद्गृहे पुस्तकं देवी पूजितं चैव तिष्ठति न मारी न च दुर्भिक्षं नोपसर्गभयं क्वचित् सर्पादिभूतयक्षाद्या नश्यन्ति नात्र संशयः श्रीगोपालो महादेवी वसेत्तस्य गृहे सदा गृहे यत्र सहस्रं च नाम्नां तिष्ठति पूजितम् इति श्री सम्मोहनतन्त्रे पार्वतीश्वरसंवादे श्रीगोपालसहस्रनामस्तोत्रस्य माहात्म्यं सम्पूर्णम्।